ओम अस्य श्री ऋण विमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋण विमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋण विमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋण विमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋण विमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋण विमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋण विमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋण विमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋण विमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋण विमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋण विमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋण विमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं
सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः
षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये। एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये। एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलं एकमेवाद्वितीयं तु नमामि ऋणमुक्तये। एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये। सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये। एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः। सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। महागणपतिं वन्दे महासेतुं महाबलं
एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये
सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लांबरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्तांबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पै पूज्यमानं नमामि ऋणमुक्तये कृष्णांबरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं
षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये एतद्ऋणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओम अस्य श्री ऋणविमोचन महागणपति स्तोत्रमस्य शुक्राचार्य ऋषिः ऋणविमोचन महागणपतिर्देवता अनुष्टुप् छन्दः ऋणविमोचन महागणपति प्रीत्यर्थे जप विनियोगः। ओम स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपतिं वन्दे महासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं त्वेकदन्तम् एकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये
पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पै पूज्यमानं नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पै पूज्यमानं नमामि ऋणमुक्तये एतदृणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य ऋणच्छेदो न संशयः सहस्रदशकं कृत्वा ऋणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्।